ईशानास्तृतीये धामन्न धैर्ययन्तः ॐ अग्नेन यसुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् यो योद्धस्मज्जुहुरानमेनो भूयिष्ठान्ते नमोक्तिं विधेम। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। हिताय सर्वलोकानां निग्रहाय च दुष्कृतां धर्म संस्थापनार्थाय प्रणम्य परमेश्वरं। यत्र यत्र स्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां श्री शिवाय नमो नमः। शुचो देशो समासीनो यथावत् कल्पितासन् जितेन्द्रियो जितप्राणचित्तयेत् शिवमव्ययम् यत्पुण्डरीकान्तरसन्निविष्टः स्वतेजसा व्याप्तनभोऽवकाशम् अतीन्द्रियसूक्ष्ममनन्तमादध्यायत् परानन्दमोकादमीशम्।